प्रणम्य शीर्षादेवं गौरीपुत्रं विनायकं पत्यावासं स्मरे नित्यमायुकामार्थसिद्धये प्रथम वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिगाक्षं गजवक्रतं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विक्रमेव च सप्तं विघ्नराजं च धूम्रवर्णं तथाष्टकं नवं बालचन्द्रं च दशम तो विनायकम् एकादशं गणपति द्वादशं तो गजानन द्वादशैतानि नामानि त्रिसन्ध्यं य पठे नरनत्विज्ञप्यं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यान् धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिमाशय फलं लभेत सर्वश्रेण सिद्धि च लभते नात्र संशय अष्टाभ्यो ब्राह्मणेभ्यो लिखित्वा समर्पयेत तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादता ओम महा गणपतिये नमः। આ સંધ્યા ટાણે બોલવાનો શ્લોક? હા સંધ્યા ટાણે, હા સંધ્યા ટાઈમે બોલવાનો નહીં આ શ્લોક? હા